अर्जुन उवाच कैर्लिङ्गैस्त्रीन् गुणानेता कैर्लिङ्गैस्त्रीन् गुणानेता कैर्लिङ्गैस्त्रीन् गुणानेता नतीतो भवति प्रभो नतीतो भवति प्रभो नतीतो भवति प्रभो किमाचारः कथञ्चैतांस् किमाचारः कथञ्चैतांस् किमाचारः कथञ्चैतांस् त्रीन् गुणानतिवर्तते त्रीन् गुणानतिवर्तते त्रीन् गुणानतिवर्तते अर्जुन उवाच कैर्लिङ्गैस्त्रीन् गुणानेता नतीतो भवति प्रभो किमाचारः कथञ्चैतांस् त्रीन् गुणानतिवर्तते अर्जुन उवाच कैर्लिङ्गैस्त्रीन् गुणानेता नतीतो भवति प्रभो किमाचारः कथञ्चैतांस् त्रीन् गुणानतिवर्तते अर्जुन उवाच कैर्लिङ्गैस्त्रीन् गुणानेता नतीतो भवति प्रभो किमाचारः कथञ्चैतांस् त्रीन् गुणानतिवर्तते।